वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः भाषाभ्यासिभ्यः नमः। शुद्धिकौमुदी वर्गे इदमस्ति विंशतितमं सत्रम्। पूर्वतनसत्रे वयं क्षेपणीशब्दविषये ज्ञातवन्तः, ततः अग्रे अद्य पठामः। शुद्धिकौमुदीपुस्तके चतुस्सप्ततितमं पृष्ठम् अस्ति। वाक्यमस्ति, पत्रवितरकः पत्राणि वितरति। पत्राचारव्यवस्थायां प्रतिदिनं बहूनि पत्राणि आगच्छन्ति। तानि सर्वाणि पत्राणि स्वीकृत्य कश्चन गृहं गृहं गत्वा वितरति, सः पत्रवितरकः इति वयं वदामः। तादृशः पत्रवितरकः पत्राणि वितरति इति वाक्यम् अस्ति। किन्तु ग्रन्थकारः लिखति पत्रवितारकः इति प्रयोक्तव्यम्। यः वितरणं करोति सः वितरकः न अपि तु वितारकः। किमर्थम् इति चेत्, नुल् तृचौ इति सूत्रेण नुल् प्रत्यये कृते सति, तृ धातुः पुरतः नुल् प्रत्ययः, इत्वोत्वाभ्यां गुणवृद्धौ विप्रतिषेधेन इति किञ्चन सूत्रम् अस्ति। तेन सूत्रेण वृद्धिः भवति। वृद्धिः भवति चेत् आ इति दीर्घः आगच्छति, तस्मात् कारणात् वितारकः इति रूपम्। नुलि नुलि प्रत्यये कृते सति तरकः इति रूपं तु न भवति एव। वि इति उपसर्गः, वि तारकः वितारकः, वितारकः इत्येव प्रयोक्तव्यम्। एषा ग्रन्थकारस्य स्पष्टा धारणा अस्ति। तथापि सः लिखति, अथवा यदि वितरकः इत्यपि साधनीयः एव, वितरकः इति शब्दः अपि साधनीयः एव इति आग्रहः, तर्हि एवं व्युत्पाद्यताम्। व्युत्पादयितुमपि कञ्चन मार्गं दर्शयति ग्रन्थकारः। कथम् इति चेत्, वितरतीति वितरः, तरतीति तरः, वि उपसर्गः, वितरतीति वितरः, पचादि अच् अच् प्रत्ययेन तद्रूपं सिद्धं भवति। तरः एव तरकः, स्वार्थे कप्रत्ययः, बालः एव बालकः इति यथा वदामः तथैव तरः एव तरकः, वितरः एव वितरकः इति स्वार्थे कप्रत्ययं कृत्वा वितरकः इति कथमपि साधयितुं शक्यम्। ग्रन्थकारः पुनः लिखति, एतदत्र स्मर्तव्यं यत् स्थितस्य गतेः चिन्तनाय दर्शितः मार्गः एषः। स्थितस्य गतिः चिन्तनीया इति प्रसिद्धं किञ्चित् वचनम् अस्ति। इदानीमेव स्थितमस्ति, तस्य काचित् गतिः कल्पनीया चिन्तनीया इति कृत्वा मार्गान्तरं सूच्यते, तथा सूचितम् एतदेव। प्रामाणिकप्रयोगाभावे तु अस्माभिः क्रियमाणः वितरकशब्दस्य प्रयोगः अनुचितः एव स्यात्।
अतः अस्माभिः कुत्रापि महाकाव्येषु वा अन्यत्र कुत्रापि वा प्रामाणिकः प्रयोगः अस्ति वा इति परिशीलनीयम्। यदि तादृशः प्रयोगः अस्ति तर्हि एवमपि साधयितुं शक्यते इति मार्गः दर्शितः अस्ति। यदि तादृशः प्रामाणिकः प्रयोगः प्रदर्श्यते तदनन्तरं वयं धैर्येण वितरकः इति प्रयोगं कर्तुं शक्नुमः। तावत्पर्यन्तं तु वितारकः इति प्रयोगः एव वरम् इति ग्रन्थकारस्य स्पष्टः अभिप्रायः। एषः शब्दः कार्यकर्तॄणाम् अस्माकम् अत्यन्तम् उपयोगी अस्ति। वर्गान् सञ्चालयामः, वर्गे भोजनव्यवस्था भवति, भोजनस्य वितरणं यः करोति सः वितरकः इति वयं वदामः। भोजनवितरकाः सर्वे आगच्छन्तु, सूचनां दद्मः, भोजनवितरकाः सम्यक् परिवेषणं कुर्वन्तु इत्यादिकं वदामः। अस्माभिः जागरूकैः भवितव्यं। भोजनवितारकाः, वितारकाः सर्वे आगच्छन्तु, एवमेव वाक्यस्य प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, सः चलचित्रं द्रष्टुं गतवान्। चलचित्रं द्रष्टुं गतवान्। चलचित्रम् इति शब्दस्य प्रयोगः कृतः अस्ति अस्मिन् वाक्ये। चलचित्रम् इति रूपं साधु एव, विशेषतया केषुचित् राज्येषु अस्मिन्नर्थे चित्रपटः इति शब्दस्य प्रयोगः क्रियते, क्रियतां नाम चलचित्रम् इति अस्मिन् वाक्ये प्रयोगः कृतः अस्ति। चलचित्रम् इति रूपं साधु एव, एतस्मिन्नेव अर्थे चलचित्रम् इति चलनचित्रम् इति वा अपि प्रयोक्तुं शक्यम्। अतः समाने अर्थे चलचित्रं, चलचित्रं, चलनचित्रम् इति त्रीणि अपि रूपाणि प्रयोक्तुं शक्यन्ते। यद्वयं चित्रं चलं भवति, यत् चित्रं चलं भवति तत् चलचित्रं, चलञ्च तत् चित्रञ्च चलचित्रम्। अनन्तरं चलं लोलं चलाचलम् इति हि अमरः। कः अर्थः चलशब्दस्य इति चेत् यः चञ्चलः अस्ति। चलचित्रस्य व्यवस्थां वयं जानीमः एव, तत्र चित्रं यद् दृश्यते तद् स्थिरं न तिष्ठति, चलत् भवति, अतीव चञ्चलं भवति, तच्चलं चित्रं तत्। अतः चलचित्रम् इति प्रयोक्तुं शक्यमेव। यत् चित्रं चलत् भवति तत् भवति चलचित्रं, चलत् चित्रं, चलचित्रं शत्रन्तं रूपमस्ति। चलन् बालकः, चलन्ती बालिका, चलत् चित्रं, चलचित्रम्। कर्मधारयसमासः अत्र। अनन्तरं तर्हि चलचित्रं साधु, चलचित्रं तदपि साधु, इतः परं शिष्टमस्ति चलनचित्रम् इति। चलनोपेतं चित्रं चलनचित्रं, चलनेन उपेतं सहितं, चलनेन उपेतं चित्रं चलनचित्रम्। अतः त्रीणि अपि पदानि साधूनि एव, चलचित्रं, चलचित्रं, चलनचित्रं, त्रीणि अपि पदानि साधूनि सन्ति। यस्य कस्यापि पदस्य प्रयोगं कर्तुं भवन्तः अर्हन्ति। अग्रिमं वाक्यं शुद्धिकौमुदी पुस्तके पञ्चसप्ततितमं पृष्ठं। प्रथमं वाक्यमस्ति, सः तैत्तरीयोपनिषदं पठति। वाक्यम् एवमस्ति,
तैतरीयम् इति अपशब्दः, तैतिरीयम् इति प्रयोक्तव्यम् इकारघटितं परं तैतिरीयम् इति। किमर्थं तैतिरीयम् इति नाम आगतम् इति चेत्, तित्तिरिः नाम कश्चन ऋषिः, पक्षिविशेषः अपि अस्ति अत्र तु, तित्तिरिः नाम कश्चन ऋषिः, तत्सम्बद्धं तैतिरीयम्। यदि ऋषेः नाम तैतरिः इति स्यात् तर्हि तैतरीयम् इति शब्दः साधुः स्यात्, किन्तु तन्नामकः ऋषिः नास्ति, तैतरिनामकः ऋषिः नास्ति, तित्तिरिनामकः ऋषिः अस्ति। ऋषेः नाम तु तित्तिरिः इति, तस्मात् तैत्तिरीयम् इत्येव शुद्धम्। तर्हि तैत्तिरीयोपनिषत्, ताम् उपनिषदं पठति चेत् तैत्तिरीयोपनिषदं पठति इति वाक्यस्य प्रयोगः भवितुम् अर्हति। अग्रिमं वाक्यमस्ति, पुनश्चिन्तनाय एषः सकालः। इदानीं देशस्य परिस्थितिः विलक्षणा अस्ति। वयम् अस्माकं शैक्षणिककार्याणि सर्वाणि यथापूर्वमेव सञ्चालयितुं न शक्नुमः, अतः इदानीम् अस्माकं शिक्षणं कीदृशं भवेत् इति पुनश्चिन्तनं करणीयमस्ति। अतः पुनश्चिन्तनाय एषः सकालः इति वाक्यस्य प्रयोगः कृतः अस्ति। सकालः इति प्रयोगः अस्थाने, एतद् वाक्यं योग्यं नास्ति। पुनश्चिन्तनाय एषः सकालः इति न वक्तव्यम्। तर्हि किं वक्तव्यमिति चेत्, पुनश्चिन्तनाय एषः सुकालः इति वा योग्यः कालः इति वा प्रयोगः करणीयः। सकालः इति न वक्तव्यम्, किन्तु अस्माकं भाषायां तथा प्रयोगः क्रियते खलु इति केचन पृच्छेयुः। क्रियतां नाम संस्कृते तु तथा प्रयोगः न करणीयः। किमर्थम् इति चेत्, सकालः इत्यस्य अर्थः भवेत् कालेन सहितः इति। सपुत्रः इत्युक्ते पुत्रेण सहितः सपुत्रः। सकालः इति उच्यते चेत् कालेन सहितः सकालः भवितुमर्हति, किन्तु अत्र पुनश्चिन्तनाय एषः सकालः इति वाक्ये कालसहितत्वं न अत्र अभिप्रेतम्। शोभनः योग्यः कालः अभिप्रेतः, एषः कालः एव योग्यः तदभिप्रेतम्, अतः तदनुगुणः एव पदप्रयोगः अत्र करणीयः। सकालः इति प्रादेशिकभाषायां प्रयुज्यते, तत् अनुकुर्वद्भिः औचित्यम् अचिन्तयद्भिः कैश्चित् सुकालार्थे सकालशब्दः प्रयुज्येत, स च दोषाय एव। अतः इदानीम् अस्माकं शिक्षणविषये पुनश्चिन्तनाय एषः सुकालः अथवा योग्यः कालः। एतत् सदृशमेव शब्दद्वयं वाक्यद्वयं पुनः उच्यते, सः एतत् कार्यं कर्तुं सक्षमः अस्ति। एतत् कार्यं कर्तुं सः सक्षमः अस्ति, अत्रापि सक्षमः इति अस्थाने। किमर्थम् इति चेत्, क्षमः इति एतावता एव अलम्,
सः एतत् कार्यं कर्तुं क्षमः, पर्याप्तं तावदेव। क्षमः नाम समर्थः इति अर्थः। सः कार्यकरणे समर्थः अस्ति इत्येषः अर्थः अत्र विवक्षितः। तम् अर्थं गमयितुं क्षमशब्दः समर्थः अस्ति। पुनः किमर्थं सक्षमः इति वक्तव्यम्? सक्षमः इति यदि उच्यते तर्हि सक्षमः नाम क्षमेण समर्थेन सहितः इति अर्थः। पूर्वं यथा उक्तं सपुत्रः इति उच्यते चेत् पुत्रेण सहितः सपुत्रः। तर्हि क्षमेण अन्येन केनचित् जनेन सहितः भवति सक्षमः इति भवति। अतः अत्र तु समर्थः एव विवक्षते, न तु समर्थेन सहितः कश्चित् अन्यः। तस्मात् क्षमशब्दप्रयोगमात्रं पर्याप्तम्, सक्षमशब्देन नार्थः, अपेक्षितः अर्थः न सिध्यति। तस्मात् कारणात् सः जनः व्याकरणपठने क्षमः अस्ति, सर्वं विषयम् अवगन्तुं सः क्षमः अस्ति, शुद्धभाषाप्रयोगं कर्तुं क्षमः अस्ति, तथा वक्तव्यं, न तु सक्षमः अस्ति इति। एवमेव सशक्तप्रभृतयः अपि, शक्तः इत्यनेनैव इष्टसिद्धिः, सः इत्यस्य योजनं न आवश्यकम्। किन्तु बहूनां मुखात् एषः प्रयोगः अपि श्रूयते, सः एतत् कार्यं कर्तुं सशक्तः अस्ति, सक्षमः अस्ति, नावश्यकं शक्तः अस्ति, क्षमः अस्ति इति कथनेनैव तात्पर्यं सिध्यति। अग्रिमं वाक्यमस्ति, एतादृशः दृष्टिकोणः न युक्तः। चतुर्भिः कार्यकर्तृभिः कार्यविषये किमपि चिन्तनं क्रियमाणम् अस्ति, तदा कश्चन वदति मम एवम् अभिप्रायः इति वक्तुम् इच्छति सः। सः वदति भवतां चिन्तनं यदस्ति तत् भवताम् एतादृशः दृष्टिकोणः न युक्तः इति वाक्यं वदति। अत्रापि दृष्टिकोणः इति अस्थाने प्रयोगः। तर्हि किं वक्तव्यम् इति चेत् दृष्टिः इति चिन्तनम् इति वा प्रयोक्तव्यम्? यथा पूर्वम् उक्तं, सः वदति मम दृष्टिः एवमस्ति, मम दृष्टिकोणः एवमस्ति न, मम दृष्टिः एवमस्ति, मम चिन्तनम् एवमस्ति, तथा वक्तव्यं, न तु दृष्टिकोणः इति। किमर्थम् इति चेत् दृष्टिः नाम दर्शनं, ज्ञानं वा। कोणशब्दस्य गृहादीनाम् एकदेशः, गृहस्य एकः भागः कोणः इति वा, दिशोः विदिशोः वा मध्यभागः कोणशब्देन, अथवा रेखयोः सन्धिस्थानं, रेखाद्वयमस्ति तयोः रेखयोः सन्धिः यत्र भवति तद् स्थानं, रेखयोः सन्धिस्थानम् इत्यादयः अर्थाः सन्ति। प्रकृतवाक्ये कोणशब्दवाचकस्य अर्थस्य न कापि प्रसक्तिः, चिन्तनस्य ज्ञानस्य वा अयुक्तता वक्तुम् इष्यते। चिन्तनं चिन्तनं यदस्ति अथवा दृष्टिकोणः अनुचितः इति वदन्नस्ति किल, अतः सः चिन्तनस्य ज्ञानस्य वा अयुक्तता वक्तुम् इष्यते तेन, तदर्थं दृष्टिशब्दप्रयोगमात्रं पर्याप्तम्, कोणशब्दस्य प्रयोगः अत्र न आवश्यकः
अतः एतादृशेषु विषयेषु अस्मिन् विषये भवतः दृष्टिकोणः कः इति प्रश्नः न करणीयः। एतस्मिन् विषये भवतः दृष्टिः का अस्ति अथवा भवतः चिन्तनं किम् अस्ति, एवं वाक्यप्रयोगः करणीयः। एवमेव अन्येन दृष्टिकोणेन चिन्तयामः चेत् इत्यपि न वक्तव्यम्, अन्यया दृष्ट्या चिन्तयामः चेत् एवं, तथैव वाक्यप्रयोगः करणीयः, कोणशब्दस्य आवश्यकता नास्ति। अग्रिमं वाक्यमस्ति, अधीनस्थाभ्यः संस्थाभ्यः तेन पत्रं प्रेषितम्। मुख्यः कार्यालयः अस्ति, अन्ये केचन कार्यालयाः तदधीनाः सन्ति, ते सर्वे कार्यालयाः दूरे दूरे सन्ति, तेभ्यः सर्वेभ्यः कार्यालयेभ्यः पत्रं प्रेषितम्। तदा वाक्यप्रयोगः क्रियते, तेन अधीनस्थाभ्यः संस्थाभ्यः पत्रं प्रेषितम्। अधीनस्थाभ्यः इति प्रयोगः अस्थाने, अधीनाभ्यः इति प्रयोक्तव्यम्, अधीनाभ्यः संस्थाभ्यः पर्याप्तम्। अधीनः नाम अस्वतन्त्रः आश्रितः वा, मुख्यः कार्यालयः अस्ति, अन्ये सर्वे कार्यालयाः तदधीनाः सन्ति नाम तदाश्रिताः सन्ति इत्यर्थः। अधीनाः संस्थाः इति प्रयोगेण एव इष्टसिद्धिः भवति, अधीनाभ्यः सर्वाभ्यः संस्थाभ्यः पत्रं प्रेषितम् इति कथनेनैव इष्टसिद्धिः भवति। अधीनस्थाभ्यः इति किमर्थं न वक्तव्यम्? तत्सदृशाः शब्दाः सन्ति खलु गृहस्थादयः इति पृच्छन्ति चेत्, गृहस्थः इत्यादौ गृहेषु तिष्ठति इति गृहस्थः इति विग्रहः, तत्र गृहशब्दस्य अधिकरणता, तथा अधिकरणता अधीनशब्दस्य अत्र नास्ति, येन अधीनस्थशब्दः व्युत्पाद्येत। तस्मात् कारणात् अधीनस्थाः कार्यालयाः इति प्रयोगः न करणीयः। अधीनाः कार्यालयः तावता एव इष्टसिद्धिः भवति चेत् पुनः एकं वर्णं वा वर्णद्वयं वा किमर्थं वा वयं वदेम। अधीनाः कार्यालयाः सन्ति, अधीनेभ्यः कार्यालयेभ्यः पत्रं प्रेषयति इति प्रयोगः वरम्। अग्रिमं वाक्यमस्ति, चातकपक्षिरिव, चातकपक्षिरपि मेघं न याचते, चातकपक्षिरपि मेघं न याचते। चातकपक्षी यदि याचते इन्द्रमेव याचते, शक्रादन्यं न याचते इत्यस्ति। तद् मनसि निधाय वाक्यप्रयोगं कुर्वन्नस्ति, चातकपक्षिरपि मेघं न याचते। चातकपक्षिः इति अपशब्दः, यद्यपि एतद् अतीवसरलम् अस्ति किन्तु बहवः अस्मिन् विषये दोषं कुर्वन्ति, अतः विशेषतया लिखितम् अस्ति। चातकपक्षी इति प्रयोक्तव्यम्, पक्षौ अस्य स्तः इति पक्षी। इनि प्रत्ययः अत्र अत इनि ठनौ इति सूत्रेण, इनि प्रत्ययान्तत्वात् सः शब्दः नकारान्तः, इनि प्रत्ययः अस्ति नकारान्तः अस्ति, इन्नन्तः अस्ति, न तु इकारान्तः। पक्षिः इति
इकारान्तत्वेन वदन् सः दोषं कृतवान्। अतः तथा न वक्तव्यं, पक्षी नकारान्तत्वेन प्रयोगः करणीयः। प्रथमाविभक्ति एकवचने पक्षी इति भवति। इन्नन्तस्य प्रथमैकवचनान्ते ईकारस्य श्रवणं भवति पक्षी इति रूपं। गुणी, धनी, करी इत्यादि रूपाणि यथा भवन्ति तथा पक्षी इत्यपि रूपं। तत्र इकारस्य ह्रस्वत्वं विसर्गश्रवणं वा नास्ति। अतः पक्षिः इति प्रयोगः अज्ञानमूलः एव। पूर्वं तु समर्थनं कृतवान् अस्ति कष्टेन, वितारकः वितरकः इत्यपि साधयितुं शक्यते इति। पक्षिः इति तु केनापि सूत्रेण साधयितुं न शक्यते। स्पष्टं लिखति सः, पक्षी इत्येव प्रयोक्तव्यम्। पक्षिः इति प्रयोगं यदि करोति सः प्रयोगः अज्ञानमूलः अस्ति, तथा प्रयोगः न करणीयः। अनन्तरमस्ति कार्यस्य सफलतायै विशेषप्रयत्नः करणीयः। विशेषप्रयत्नः इति प्रयोगः न दोषाय। कश्चन प्रयोगं करोति इति चिन्त्यताम्, विशेषप्रयोगः इत्येव प्रयोगं करोति चेत् सः प्रयोगः दोषाय इति न चिन्तनीयम्। क्षन्तव्यम्, अद्यतनपाठम् अत्रैव उपसंहरामि।